नमस्कार। अस्मिन् वाग्विवादे प्रतियोगितायां भवतां सर्वेषां हार्दिकं स्वागतम्। अधुना मंचे पक्षः आमन्त्रितः अस्ति। नमः सर्वेभ्यः। अहमस्मि शुभमः। अहम् अधुना अद्य अस्य विषयस्य पक्षे उपरि वदामि। विषयः अस्ति एकः राष्ट्रः एकः चुनावः। एकः राष्ट्रः एकः चुनावः अर्थात् यह व्यवस्था यस्मिन् लोकसभायाः विधानसभायाः पञ्चायत्याः मतदातानां सूचीम् एकस्मिन् समये एव सज्जीकरणं भवेत् एवं लोकसभायाः विधानसभायाः चुनावं मतदातानाम् एकस्मिन् समये एव मतदानं करिष्यन्ति। अधुना प्रश्नम् अस्ति, एषा व्यवस्थायाः उपयोगिता किमर्थम्? उत्तरम् अस्ति, यदा वारं वारं चुनावं भविष्यति तदा सर्वकारः राष्ट्रनीति निर्माणं त्यक्त्वा चुनाव नीतिं निर्माणं कर्तुं व्यस्ताः सन्ति। एवं ते जनाः निर्वाचनजन्य निष्ठायाः परिपालनं कर्तुम् असमर्थाः सन्ति। द्वितीयं कारणम् अस्ति, यदा वारं वारं चुनावं भवति तदा वारं वारं आदर्श चुनाव संहिता अपि संस्थापिता भविष्यति। आदर्श आचार संहिता अर्थात एषा अवधि यस्मिन् काले कोऽपि सर्वकारः कश्चित् निर्णयं, विकासमूलक निर्णयं, नीति विषयक निर्णयं कर्तुम् असमर्थाः सन्ति। गतवर्षे जून मास आरभ्य डिसेम्बर मास पर्यन्तं 60+100 दिनेषु 19+100 दिने आदर्श आचार संहिता संस्थापिता आसीत्, यस्मिन् काले कोऽपि निर्णयं, कोऽपि लोक कल्याण मूलक निर्णयं न अभवत्। चुनाव आयोजनस्य कृते विभिन्न क्षेत्रेषु जनाः सहयोगं प्राप्तं करोति, यथा शिक्षकाः, बैंक कर्मचारिणां, स्वास्थ्य कर्मचारिणाम् आदि इत्यादि। यदा वारं वारं चुनाव भविष्यति तदा स्वास्थ्य संस्थायाः, शिक्षा संस्थायाः, वाणिज्य संस्थायाः अपि वारं वारं अवरुद्धं भविष्यति। 2014 तमे वर्षे एक अध्ययनम् आसीत् यस्मिन् एका सूचना प्रकाशितम् अभवत्, यदि लोकसभा विधानसभा चुनावम् एकस्मिन् काले एव भविष्यति तर्हि समग्र व्ययात् 50 अंशे एव चुनावं सम्पादितं भविष्यति। यदा वारं वारं चुनावं भविष्यति तदा वारं वारं समाजस्य ध्रुवीकरणं भविष्यति। सतेकस्य एकं वार्ता यत् अस्ति कि सतेकस्य वार्ता अस्ति, इदं समयः अस्ति भारतस्य कृते पताकायां विश्वस्य पटले उपरि लोलयितुं। तस्मात् कारणात् अस्य व्यवस्थायाः शीघ्रातिशीघ्रं समाप्तं भवेत् इति मम आग्रहः। अधुना मंचे विपक्षः आमन्त्रितः अस्ति। नमस्कार। अहम् आदर्शः अद्यतन विषयस्य विपक्षे स्ववार्तां वदिष्यामि। महोदय, यदा एषः भाजपा सर्वकारः अस्माकं देशे आगतः तर्हि अस्य सर्वकारस्य केवलम् एकमेव मतमस्ति, एकः। अर्थात् वयं किञ्चित् समय पूर्वे एव अस्माकं देशे दृष्टवन्तः यथा एषः सर्वकारः कृतवान् एक राष्ट्रः एका परीक्षा। तस्य दुष्परिणामं किमस्ति महोदय? तस्य दुष्परिणामम् एतदेव अस्ति यत् परीक्षाकाल पूर्वे एव छात्रेषु परीक्षापत्राणि वितरन्ति स्म। अर्थात् अनेक छात्राः संघर्षं कृतवन्तः, अपि च परीक्षायाः भावे न्यूनताम् आगच्छति। अहं किमर्थं वदामि महोदय? अहम् इत्यर्थं वदामि यत् विविधता भारतस्य विशेषता अस्ति। सर्वत्र एकीकरणं कारणात् भारतस्य लौकिकमूल्ये, भारतस्य भारतीयत्वे निश्चयेन न्यूनताम् आगच्छति। अहं किमर्थम् एतस्य विषयस्य विपक्षे वदिष्यामि? महोदय, अहं मन्ये यत् आर्थिकलाभः एतस्याः नीत्या भविष्यति एव, किन्तु आर्थिक लाभकारणात् वयं लोकतान्त्रिक मूल्यानां हननं
निश्चयेन न कुर्मः यतोहि वयं लोकतन्त्रे निवसामः वयं राजतन्त्रे न निवसामः। मुदा प्रथमविषयः अस्ति अस्माकं देशे राष्ट्रियचुनावेषु राष्ट्रियविषयाः भवन्ति यथा पाकिस्तान विषयः अन्य राष्ट्रियविषयाः सुरक्षा विषयाः। महोदय अस्माकं राजकीय चुनावेषु लौकिकविषयाः भवन्ति जलं मार्गनिर्माणम् औषधालयं विद्यालयं च। यदि वयं लोकतान्त्रिक पद्धत्यां केन्द्रीय चुनावः अपि च राजकीय चुनावः एकस्मिन् समये एव कुर्मः तर्हि राष्ट्रियविषयाः निश्चयेन लौकिकविषयेषु हावी भविष्यन्ति अपि च लौकिकविषयाणां क्षीणता भविष्यति। अतः एव अहं चिन्तयामि द्वयोः एकस्मिन् समये न भवेत्। महोदय चुनावद्वारा सर्वकारस्य उत्तरदायित्वभावमपि जनैः परीक्ष्यते तथा सर्वकारः लोकहिताय कार्यं करोति। यदा सर्वकारः लोकहिताय कार्यं न करोति तस्मिन् समये जनाः परिवर्तनं कुर्वन्ति। यदि वयम् एकस्मिन् समये चुनाव करिष्यामः तर्हि तु परिवर्तनस्य कालः 5 वर्ष अनन्तरम् आगमिष्यति। अतः अहं चिन्तयामि अकौण्टेबिलिटी इति समये अपि सर्वकारः द्रष्टुं न शक्नोति। महोदय अस्माकं संविधाने एव एतत् प्रयोजनमस्ति यत् राष्ट्रपतिः शासनम् अस्माकं देशे भवितुं शक्नोति। यदि अस्माकं देशे आपत्तिकाले राष्ट्रपतिशासनं भवति तर्हि सा विधानसभा भङ्गा भविष्यति। तस्मिन् समये चुनाव करणीयमेव। इति कथं वदन्ति एक राष्ट्रे चुनाव भविष्यति राष्ट्रपतिशासनकारणात् विधानसभा भङ्गा भविष्यति तर्हि पुनः चुनाव भविष्यति एव। महोदय अहं जानामि अधुना अपि अस्माकं भारते पूर्णतया शिक्षिताः जनाः न सन्ति। अधुना अपि ते धर्मविषये जातिविषये इत्येतर विषयेषु विचारं कृत्वा मतदानं कुर्वन्ति। यदि वयं तस्मिन् समये सर्वे चुनावाः एकस्मिन् समये कुर्मः तर्हि निश्चयेन लोकतान्त्रिकभावनां क्षीणताम् आगमिष्यति एव। अपि च अस्माकं जनतन्त्रः अस्माकं लोकतन्त्रः राजतन्त्रं प्रति गमिष्यति। महोदय एक राष्ट्र एक चुनाव समये अपि निश्चयेन सम्पूर्ण व्यवस्था एक व्यक्ति प्रधान भविष्यति। लोकतन्त्रे यथा चाणक्यः कथितवान् महोदय यथा राजा तथा प्रजा किन्तु परिवर्तनं कृत्वा वक्तुम् इच्छामि यथा प्रजा तथा राजा। लोकतन्त्रे तु प्रजा राजा अस्ति अपि च राजा सेवकः अस्ति। अतः एव व्यक्ति प्रधान समाजात् रक्षणाय एक राष्ट्र एक चुनाव अस्माकं देशे न भवेत् इति उक्त्वा स्वकार्यं विरमामि। धन्यवादः।